गणनान्त्वा गणपतिं भवामहे कविं कवीनामुपमस्रवम् ज्येष्ठराजं ब्रह्मणस्पत आनशृण्वन्नोतिभिः ॐ महागणाधिपतये नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः। स्थिरैरङ्गैः सुस्तुवागं सस्तनोभिः वेशेम देवहितं यदायुः स्वस्ति न पूषा विश्वास्त्राक्षो अरिष्टन्नेमिः स्वस्ति नो बृहस्पतिर्ददातु। ॐ शान्ति शान्ति शान्ति। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं हत्तासि त्वमेव कल्पितं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं ऋतुं वच्मि सत्यं वच्मि अवत्वमाम् अववत्तारम् अवश्रोतारम् अवदातारम् अवानोचन भवशिष्यम् अवपश्यात् अवपुरस्तात् अव उत्तरात् अवदक्षिणात् अवचोद्वात् अवदरात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाग्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वलयमेष्टति। त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थयातीतः त्वं कालत्रयातीतः त्वां मूलाधारस्थितोऽसि नित्यं त्वां शक्तित्रयात्मकः त्वां योगिनो जायन्ते नित्यं त्वं ब्रह्मस्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्नस्त्वं वायस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूद्भवस्वरो गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अध्ययनं तुलसितं तारेण बुद्धम् एतत्तव मनुष्यरूपं तकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारशान्तरूपं बिन्दुरत्तररूपं नादः सन्धानं सङ्गमिता सन्धिः सैषा गणेशविद्यः गणकर्षिः नित्यो गायत्री छन्दः गणपतिर्देवता। ॐ गं गणाधिपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं चवरदं हस्ते बिभ्राणं मूषिकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पसुपूजितं भक्तानुकम्पितं देवं जगत्कारुणमच्युतम् आविर्भूतं चतुष्टादौ प्रकृतेः पुरुषात् परम् एवं जायन्ति यो नित्यं स योगी योगिनां वरः। ॐ नमो रातपतये ॐ नमो गणपतये नमः प्रमदपतये नमोऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। थैंक यू।